तस्मासि नित्यम् प्रजम् वच्मि सत्यम् वच्मि अवत्वम् माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवादोचानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात् अवदक्षिणात् अवचोर्ध्वात् अवोत्तरात् सर्वतो माम् पाहि पाहि समन्तात् त्वम् वाङ्मयस्त्वम् चिन्मयः त्वमानन्दमयस्त्वम् ब्रह्ममयः त्वम् सच्चिदानन्दासि त्वम् प्रत्यक्षम् ब्रह्मासि त्वम् ज्ञानमयो विज्ञानमयोऽसि सर्वम् जगदिदम् तत्त्वो जायते सर्वम् जगदिदम् तत्तस्तिष्ठति सर्वम् जगदिदम् त्वयि लयमेष्यति सर्वम् जगदिदम् त्वयि प्रत्येति त्वम् भूमिरापो नयोनिदो नमः त्वम् चत्वारि वाक्पदानि त्वम् गुणत्रयाधीतः त्वम् अवस्थात्रयाधीतः त्वम् देहत्रयाधीतः त्वम् कालत्रयाधीतः त्वम् मूलाधारे त्रिलोऽसि नित्यम् त्वम् शक्तित्रयात्मकः त्वाम् योगिनाध्यायन्ति नित्यम् त्वम् ब्रह्मास्त्वम् विष्णुस्त्वम् रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वम् वायुस्त्वम् सूर्यस्त्वम् चन्द्रमास्त्वम् ब्रह्म भूर्भुवस्वरम् गणादीम् पूर्वमुच्चार्य वर्णादीम् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितम् तारेण वृद्धम् एतत्पवनस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् सहुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निजगायत्री छन्दः महागणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो सन्धि प्रचोदयात् एकदन्तम् चतुर्हस्तम् पाशमम् दुषकारिणम् रथम् च वरदम् हस्तैर्बिभ्राणम् मूषकध्वजम् रक्तम् लम्बोदरम् शूर्पकर्णकम् रक्तवाससम् रक्तगन्धानुलिप्ताङ्गम् रक्तपुष्पै सुभूषितम् भक्तानुकम्पिनम् देवम् जगत्कारणमच्युतम् आविर्भूतम् च सृष्ट्यादौ हृदे पुरुषात् परम् एवम् ध्यायति यो नित्यम् स योगी योगिनाम् वरः नमो व्रातपदये नमो गणपदये नमः प्रमदपदये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूलये नमो नमः एतदशीर्षम् योधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्नबाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमदीयानो दिवसकृतम् पापम् नाशयति प्रातमदीयानो रात्रिकृतम् पापम् नाशयति सायम् प्रातप्रयुध्यानो पापो पापो भवति सर्वत्राधीयानो पविघ्नो भवति धर्मार्थकाममोक्षम् च विन्दति इदमदर्वशीर्षमशिष्याय न धेयम् यो यदिमोहाद्भास्यति स पापीयान् भवति सहस्रावर्तनाद्यम्यम् काममधीते तन्नमनेन साधयेत् अनेन
bhavati bhavati shinchati sabhavagni bhavati chaturyamanaschan bhavati savidyavan bhavati ityakarvana vakyam brahma dhyavaranam vidyan abhideti kadachaneti yodurvam gurai dhyajati sarishvarano paho bhavati yodajir dhyajati sarishovan bhavati samedhavan bhavati yomodayasasrena yajati sabanjila palamavabnoti yasajya samedhav yajati sasarvam labhate sasarvam labhate ashto brahmana samyagrahayitva suryavatyasvi bhavati suryagrahe mahanadyam pratimasannitau vajatva siddha mantro bhavati mahadivnavat pramuchyate mahadoshavat pramuchyate mahapapavat pramuchyate mahapratyavayat pramuchyate sasarvavidbhavati sasarvavidbhavati yamevam veda ityupanishat om shanti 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 Namo Bhagavate Rudraya Om Namaste Rudramanyava Utotanishale Namaha Namaste Astu Dhanvane Bahubhya Mutate Namaha Yatarishu Shivatama Shivam Bhagavate Tanuha Shivacharabhya Yatavataya No Rudramraya Yate Rudra Shiva Tanurra Ghora Papakashini Tayanastanuvashantamaya girishanta vijagashi Yamishan girishanta haste vibhakshastave Shivam giritratam kurumahikam shepurusham jagate Shivena vajasadva girishaccha patamasi Yadanasarva mijjagata yakshtakam sumana asate Adhyavoshadati bhakta pradamodaivyo vishake Arigashta sarvahan jambayan sarvahasayadu dhanyaha Asauryasthambro varuna utavabhrasu mangalaha Yeche magam rudra abhito dikshashrita sahasrasho vai chagum heda imahe Asavyo vasaspatini nagrivo vilohitaha Udainam gopa adrshan adrshan utahavyaha Udainam vishwa bhuta nisa drishto prayadinaha Namo astu nagrivaya sahasrakshaya viruche Adoye asya sattvanoham devyo karannamaha Pramunjatan manastamu vayorakmi yorjyam Yashtade hastarishavah paratavakavomapa Avadadyatanusvahum sahasrakshashateshute Nishirya chalyanamukha shivonasumanapava Vijyantanakkabaddino vishalyopanavagam puta Aneshannasyeshavahaturasya nishangadihi Yade hedirne dushta mahaste bahubade dhanuhu Tayasman vishvatasvama yakshmaya paribhuja Namaste astvayudhaya natataya drushtave Ubhavyam utate namo bahubhyam tavadhanvane Parite dhanvano hedirasman vrnakya vishvataha Ato yadi shujishta vare asman nidehitam Namaste astu bhagavan nishve Svaraya mahadevaya Kriyantrakaya Tripurantrakaya Tripalakni kalaya kalakni Uttaya nirakantaya Mrityunjayaya sarve Svaraya sadashivaya Sriman mahadevaya namaha Namo hiranyaya
bhagave se danye dishan chapataye namo namo vrikshe bhyo harigeshe bhya pashunam pataye namo namas saspinjarayat vishimate patinam pataye namo namo bhablushaya vidhyadine nanam pataye namo namo harigeshayo pavidine pushtanam pataye namo namo bhavasya hetye jagatam pataye namo namo rudraya tatadine kshetranam pataye namo namas sutaya handyaya vananam pataye namo namo rohitaya stapataye vrikshanam pataye namo namo mandrine manijaya kakshanam pataye namo namo bhuvantaye varivaskritaya ushadinam pataye namo namo ucchaye ghoshaya krandaya devatinam pataye namo namo krishna vitaya dhavate satvanam pataye namaha namah sahamanaya nibhyadinaha vyadininam pataye namo namah kadupaya nishangine stenanam pataye namo namo nishangina ishudimate taskaranam pataye namo namo vanchate parivanchate sayunam pataye namo namo nicherave paricharaya ranyanam pataye namo namah shriyavid Jyojigatum sadyo mushnatam pataye namo namo simadyo naktan jaradya prakhrindanam pataye namo namo ushnichine giricharaya kulunjanam pataye namo namo ishumadyo dhanvavibhyascha vo namo namo adhanvanebhya pratidhanebhyascha vo namo namo ayaschadyo vishugyanbhyascha vo namo namo asyadyo vidyabhyascha vo namo namah asinebhyashayanebhyascha vo namo namah svabhyo jagradbhyascha vo namo namah srishtabhyo davatbhyascha vo namo namah sabhabhyascha vapadibhyascha vo namo namah ashvebhyo ashvanibhyascha vo namah namah vyadinibhyo vividhyandibhyascha vo namo namah Adibhyascha vo namo namo Gritsebhyo Gritsapadibhyascha vo namo namo Pradebhyo Pradapadibhyascha vo namo namo Ganebhyo Ganapadibhyascha vo namo namo Virugebhyo Vishwarugebhyascha vo namo namo Mahabhyah Chullakebhyascha vo namo namo Radibhyo Radebhyascha vo namo namo Rade Vyascha vo namo namah senabhyasenanibhyascha vo namo namah Chatrubhyas sangrahetrubhyascha vo namo namah Rakshabhyo ratakarebhyascha vo namo namah Kularebhya karmarebhyascha vo namo namah Kunjishtebhyo nishadebhyascha vo namo namah Ishvridhyo dhanvakadbhyascha vo namo namo Svanibhyascha vo namo namah Svabhyascha padibhyascha vo namah Namo bhavaya cha rudraya cha namah Sharvaya cha pashupataye cha namo Neelagreevaya cha shidikandaya cha namah Kabardine cha yuktakeshaya cha namah Sahasrakshaya cha satatanvane cha namo Girishaya cha sipivishtaya cha namo Veenushtamaya sheshumate cha namo Prasvaya cha vamanaya cha namo Brihate cha varshiyase cha namo Vriddhaya cha samridvane cha namo Agriyaya cha pratamaya cha namah Ashamesha adhiraya cha namah Shikriyaya cha shibhyaya cha namah Urmyaya cha vasvanyaya cha namah Shrotasyaya cha dhityaya cha namo Kanishtaya cha namah Purvajaya cha parajaya cha namo Madhyamaya cha pakalpaya cha namo Jaganyaya cha budhniyaya cha namah Sobhyaya cha pratisargyaya cha namo Yamyaya cha kshemyaya cha namah Urvaryaya cha kalyaya cha namah Shrotyaya cha vasanyaya
अन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरथाय च नमः शूराय चापबिन्दते च नमो वर्मिणे च वरूदिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषु धिमते च नमस्तीक्ष्णे च वेदायुधिने च नमः स्वायुधाय च सुदन्वने च नमः श्रुत्याय च पत्याय च नमः काढ्याय च नीव्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय वट्याय च नमो वर्ष्याय च वश्याय च नमो नेद्याय च विद्युत्याय च नमः ईद्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुताय च शिवतम शिवोण सुमना भव
परमेर्दक्षाय सन्निकाय कृत्यं वसाना च रपिनाकं विप्रदाकहि विहिरित विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकं भेदयोन्यमस्मन्निपबन्धुताः सहस्राणि सहस्रदा बाहोस्तव हेतयः ताशामीशानो भगवः पराजीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रादिभूम्या तेषां सहस्रयो जने धन्मानि धन्मसि अस्मिन्नहत्यर्णरेन्दरिक्षे भवादि नीलग्रीवा श्रीकण्ठाः सर्वाः क्षमाचराः नीलग्रीवा श्रीकण्ठादिवकं रुद्रा उपश्रिताः ये वृक्षेषु षष्टिन्द्रा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिकासक्कबद्दिनः ये अन्येषु विविध्यन्ति पात्रेषु विवतो जनान् ये पदां परिरक्षयैलहृदायद्युतः ये देवतानि प्रचरन्ति श्रुतावन्तो निषङ्गिनः यदेतावन्तश्च भूयापुंसश्च दिशो रुद्राभिलस्फिरे एषापुं सहस्रयो जने पदन्मानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येन्दरिक्षे ये दिव्येषामन्नं वातो वर्षभिषभस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदीचेर्दशोदे चेर्दशोद्वास्तेभ्यो नमस्ते नो मृणयन्तु देयं विष्मो यश्च नोद्वेष्टितं भोजं भे ददामि त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् पूर्वार्थमिवबन्धनान् मृत्योर्मक्षीयमामृतात् यो रुद्रो अग्नो यो अक्षुय ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हियस्विषस्सुधन् वायो विश्वस्य क्षय विवेशजस्य यक्ष्वा महेशौ मनसाय रुद्रं नमो मसुरन्धवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वदेशयोयं शिवाभिमर्शनः एते सहस्रमयुधं भाषा मृत्यो मत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मानिशान्तकः येनाम्येनाभ्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो अग्ना विष्णो सजोष सेमा वर्धन्तु वाङ्गिरः युग्मैर्वाजे विरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिदिश्च मे धीतिश्च मे खलुश्च मे स्वरश्च मे शोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पाणश्च मे ज्ञानश्च मे सुश्च मे चित्तं च महाधीतं च मे वाच मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मनोजश्च मे सहस्र महायुश्च मे जरा च आत्मा च मे धनुश्च मे शर्म च मे वर्म च मेन्द्राणि च मे स्थानि च मे परोभुङ्क्षि च मे शरीराणि च मे जैष्ठ्यं च महाधिपत्यं च मे मन्युश्च मे वामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे बलिमा च मे प्रतिमा च मे भस्मा च मे द्रागुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे द्विजिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुहृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यश्च मे सुखं च मे सुपथं च मरुद्धं च मरुद्भिश्च मे कृप्तं च मे कृप्तिश्च मे मतिश्च मे सुमतिश्च मे
संजमे मयश्च मे प्रियंच मे लुभामश्च मे कामश्च मे सौमनसश्च मे भद्रंच मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविणंच मे यंता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वंच मे महश्च मे संविश्च मे ज्ञात्रंच मे सूश्च मे प्रसूश्च मे श्रीरंच मे भयश्च मरुदंच मे मृदंच मे यक्ष्मंच मे नामयश्च मे जीवादुश्च मे दीर्घायुत्वंच मे न मित्रंच मे भयंच मे सुखंच मे शयनंच मे शूशाच मे सुदिनंच मे ऊर्ज मे सुमृदा च मे वयश्च मे रसश्च मे घृतंच मे मधुच मे सद्भिश्च मे सबीजिश्च मे घृतिश्च मे वृष्टिश्च मे चैत्रंच महोद्भिद्यंच मे रयिश्च मे राजश्च मे पुष्टंच मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भूयश्च मे पूर्णंच मे पूर्णतरंच मे गिरिश्च मे कूयवाश्च मे नंच मे तुष्ट मे श्रीहय मे यवाश्च मे माशाश्च मे तिलाश्च मे मुग्धाश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियंगवश्च मे लवश्च मे श्यामाकाश्च मे नीवाराश्च मे अश्माश्च मे मृत्तिकाश्च मे गिरयश्च मे पर्वताश्च मे शिखराश्च मे वनस्पतयश्च मे हिरण्यश्च मे यश्च मे शीशंच मे त्रभुश्च मे श्यामंच मे लोहंच मे अभिश्च महाभश्च मे वीरुभश्च महोषधयश्च मे कृष्टपश्चंच मे कृष्टपश्चंच मे ग्राम्याश्च मे पशवारण्याश्च यज्ञेन कल्पन्तां विविदंच मे विद्धिश्च मे भूतंच मे भूतिश्च मे पशु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्धश्च मनेमश्च मलिभिश्च मे गतिश्च मे अग्निश्च महीन्द्रश्च मे सोमश्च महीन्द्रश्च मे सविता च महीन्द्रश्च मे सरस्वती च महीन्द्रश्च मे भूषा च महीन्द्रश्च मे बृहस्पतिश्च महीन्द्रश्च मे मित्रश्च महीन्द्रश्च मे वरुणश्च महीन्द्रश्च मे द्वष्टा च महीन्द्रश्च मे दाता च महीन्द्रश्च मे विष्णुश्च महीन्द्रश्च मे श्रिणौ च महीन्द्रश्च मे मरुदश्च महीन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च महीन्द्रश्च मे अन्तरिक्षं च महीन्द्रश्च मे द्यौश्च महीन्द्रश्च मे दिशश्च महीन्द्रश्च मे भूला च महीन्द्रश्च मे प्रजापतिश्च महीन्द्रश्च मे अरुंशुश्च मे रश्मिश्च मे दाभ्यश्च मेधिपतिश्च मरुपागुंशुश्च मेन्द्रव्यामश्च महेन्द्रवायवश्च मे मैत्रा वरुणश्च महाश्विनश्च मे पतिप्रस्थानश्च मे शुक्रश्च मे मन्दी च महाग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुदग्रहाश्च मे दिग्राह्याश्च महेन्द्राग्नश्च मे वैश्वदेवश्च मे मरुद्वरीराश्च मे माहेन्द्रश्च महादित्यश्च मे सावित्रश्च मे सारस्वतश्च मे भौष्णश्च मे पाग्नीपदश्च मे हानियोजनश्च मे हिन्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्णीयाश्च मे सुजश्च मे समसाश्च मे ग्रावाणश्च मे सर्वश्च उदराश्च मे धिषवणे च मे द्रोणकलशश्च मे वायव्यानि च मे भूतमृच्च महादमनीयश्च महाग्नीर्धञ्च मे हविर्दानञ्च मे गृहाश्च मे सदश्च मे पुरोराशाश्च मे पशताश्च मे पवृतश्च मे स्वकाकारश्च मे अग्निश्च मे कर्मश्च मे अर्घश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दिविश्च मे दिविश्च मे द्यौश्च मे शक्वरी रङ्गुलयोदिशश्च मे यज्ञेन कल्पन्तामृच्च मे साम च मे सोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुदश्च मे मृदञ्च मे होरात्रयो दृष्ट्या बृहद्रदन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रयोभिश्च मे त्रयोभिश्च मे दिद्यवाच्य मे दिद्यौभिः च
तस्मादशा जाय
yanta yege chobaya tataha gavo hajjine tasmad tasmad jata ajavayaha yatpurusham gyatatuhur kadidhavya kalpayan mukham kimasya kaubhahur kaburu pada ucchete brahmano asya mukham asid bahura janyakrutaha uru tadasya yadvaishyaha padyahum shudro ajayata chandrama manaso jataha chakshu suryo ajayata mukham indrascha agnyascha prana yurajayata nabhya asi antariksham shirshno dhyau samavartata padhyam bhumirdi shashotra ade tada loka gumra kalpayan detaha metam purusham mahantam aditya varnam tamasastu pare sarvani rupani vichitya dhiraha Namani kritva vivadhani yadaste dhada purastadya muda jahara chakra pravidvan pradishastadastraha tamevam vidva namuna girahavati nanya kvanta ayanaya vidyate yajnena yajnamaya janta deva tani dharmani pratamanyasan Tehanaham mahimanas sachande yatra purye svadhyā santi devāha arbhyas sambhūtak prithivyairasāsya viśvakarmana samavattadādi tasya svaśta vidatat rūpamedi tat purushasya viśvamājānam agre vedāham etam purusham mahāntam Aditya varnam tamasas parastad tamevam vidvan amrta iha bhavati nanya pandha vidyate yanaya prajapatischarati garbhe antah ajayamano bahuta vijayate tasya dhiram parijananti yonim marichidam padamichanti vedasah yo deve Yo devana purohitaha purvo yo devebhyo jataha namo ruchaya brahmaye rucham brahmam janayantaha deva agre tata bruvan yasvaivam brahmano vidyat tasya deva asanvashe krishase rashmishya vatyo aho ratre paashe nakshatrani rupam ashvino vyaptam eshtam manishanam amum manishanam sarvam manishanam sahasrasham devam vishvasham vishvasham bhuvam vishvam narayanam devam aksharam paramam padam vishvatah paramam nityam vishvam narayanam harim Vishwamevedam purushasrat vishwamupajeevati Padim vishwasyatme sarvam shashvatakam shivamachyutam Narayanam mahajneyam vishwatmanam parayanam Narayanaparo jyotiratma narayanaparah Narayanaparam brahmatattvam narayanaparah Narayanaparo Jagat sarvam drishyate suryate piva antar bahishchagat sarvam vyapya narayana sthitah anantam avyayam kavidam samudrentam vishvasambhuvam padma kosha pratikasyam hridayam chapyato mukham ato nishchapitas jante navyahuparitishtati dvaramana kulam vadi vishvasyaya dhanam mahade santatakum jivabhyas tulam padhyakosha sandhimam
tasyante sushiragam sukshnam lasmin sarvam pratishtitam tasya madhye mahanagnir vishvacar vishvato mukah sokra buddhi vajan dikshanahar madhanak kadihi yanya murtamadashayi rasmayastasya sandata sandapayati svandeha mapadata mamastakah tasya madhye vannishika aniro otvaryavastitah Nidato yada madhyastha virdyulleke vapasara Nivara sukavadhandi vidabha svadhyanupama Rasya shikarya madhye paramatma vyavastitaha Sabrahma sashivasra haristendra sokshara paramasvarad Rudakum satyam param brahma purusham krishna vingalam Udvaretam virupaksham vishvarupaya vai namo namaha Narayanaya vidmahe vasudevaya dhimahi Pranno vishnu prachodayaye Vishnodukam viryani prodasham yakpathi vani vimane rajatum Siro askavaya suttaragum sarastam vyakramana streto rukhayo vishnu radhasi vishnu Tamasi Vishnu Sapte So Vishnu Siyurasi Vishnu Nubhamasi Vaishna Vamasi Vishnu Redva Tadasya Vudhyam Nivato Vashyam Naro Yatra Neva Yavo Madanti Urukramasya Saibandhu Riddha Vishnu Pade Parame Madda Uttaha Pradat Vishnu Sabade Vidyaya Mrugona bhima kucharo girishah Yasyo rishu shukramanesho Adhikshiyanti bhuvana nirishvah Paro matrayatanu vavrdhana Pade mahitvavan vashnu vandhi Uvede vidmarajasi prathivya vishno devatvam Pavanse vitse vichakrame prathivi mesha etam Kshetraya Vishnur Manusheta Sasyanna Dhruvaso Varsya Kira Yojanasaha Urushchitikam Sujani Machakara Trishveva Prithivi Mesha Ketam Vichakrame Sharasya Sammahitva Pravishnur Astuta Vasastaviyan Veshakrityasya Saviyasya Nama Ato Deva Avantu Noyato Vishnur Vichakrame Rivya Satta Dhamma Vihim Idam Vishnur Vichakrame Tredha Nidhe Padam Samuramasya Bhagam Turen Krini Pada Vichakrame Vishnur Bhopa Ata Abhyaha Tato Dharmani Dharayenne Vishnur Dharmani Pasya Tayato Vratani Paspashe Indrasya Yujjasa Dha Tad Vishnu Paramam Padarum Tada Pasyanti Surayaha Didi Vachakshura Tadam Adhi Praso Vipanya Voja Kruvadum Sasta Nindhate Vishnu Arya Paramam Padam Parya Abhya Anandaraya Adhya Sarvasto Modi Ratra Uttama Maharbha Vali Sarvasya Abhya Sarvasya Dityye Sarvameva Dena Apnodi Sarvanjaya Gali Om Shanti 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 Om Hiranyavarnam Harim Suvarna Rajatasyadam Chandram Hiranmayim Lakshmim Jatavedo Maravaha Tam Maravaha Jatavedo Lakshmim Anapagaminim Yasyam Hiranyam Vindeyam Kamashvam Purushanaham Ashtapurvam Radamadhyam Hastinada Prabodhinim Shriyam Devi Bhavakvaye Shirma Devi Chushaham Kham Soshmitam Hiranya Prakara Madram Dandim Nurtam Tatpayandim Padme Sthitam Patmavarnam Tamiho Bhavakvaye Shriyam Chandram Prabhasam Yashasajvalantim Shriyam Loke Deva Dushtam Udaram Tam Padminim Him Saramaham Prabhadde Lakshmir Me Narshyatam Pavrde Aritya
वनस्पतिस्तवृक्षोदमिल्वः तस्य फलानि तपसा नन्दुमायान्तरायाश्च बाह्या अलक्ष्मी उपैतुमान् देव सखर्तेश्च मणिना सह प्रादुर्भूतोऽसि राष्ट्रेऽस्मिन् कीर्तिवृद्धिम् ददातु मे क्षुद्रिपासामलाम् ज्येष्ठामलक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिसर्वान्निर्मुलमेकहात् गन्धद्वारान्दुरादर्शामित्यपुष्टाम् करीषणे ईश्वरीकम् सर्वभूतानाम् दामिवो भक्वये श्रियम् मनसकाममाकूतिम् वाचः सत्यमशिमहि पशूनाम् रूपमन्नस्य मयि श्रीशयतायजः कर्दमेन प्रजाभूता मयि सम्भव कर्दम स्वयम् वासय मे कुले मातरम् पद्ममालिनीम् आवसृजन्तु स्निग्धानि चिक्लेतव समे गृहे निजदेवी मातरम् श्रियम् वासय मे कुले आद्राम् यष्करिणीम् यष्टिम् सुवर्णाम्येव मालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः आद्राम् पुष्करिणीम् पुष्टिम् पिङ्गलामृतमालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः ताम् महावः जातवेदो लक्ष्मीमनपकामिनी यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽश्वान्देयम् पुरुषाणहम् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् शान्ति शान्ति शान्तिः जातवेदशेषु न वाम सोममराटी यतो निदहादिवेदः सह पर्षदति दुर्गाणि विश्वानामेव सिन्धुम् दुरिदाग्निः तामग्निवर्णाम् तपसा ज्वलन्तीम् वै रोषणीम् कर्मफलेषु दुष्टाम् दुर्गाम् देवीहम् शरणमहम् प्रपद्ये सुदरसि दरसे नमः अग्ने त्वम् पारयानव्यो अस्मान् स्वस्ति विरति दुर्गाणि विश्वाः ऊष्य कृत्री बहुलान दुर्मी भवतोकाय धनयाय संयो विश्वानि नो दुर्गः जातवेदसिन्धुम् न नामा दुरिदादिवर्षे अग्ने अत्रिवन्मनसा कृणानो अस्माकम् बोध्यविदा तनूनाम् बृहदादितकुम् सहमानमुग्रमग्निकुम् भुवेव परमाशदस्तात् सनः परिषदति दुर्गाणि विश्वाक्षामद्देवो हरिदुरिताग्निः प्रज्ञोषिकमीड्यो अध्वरेषु सनाचहोतारभ्यस्य सर्षे स्वाञ्चाग्ने तणुवम् विप्रय स्वास्मभ्यम् सोदरमायजस्व गोभिर्जुष्टमयुजो निषिक्तम् नवेन्द्रविष्णोरम् सञ्चरेम नाकस्य वृषभमि सम्पसा नो वैष्णवीम् लोकैरमादयन्ताम् काव्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गः प्रचोदयात् वृषभो विश्वरूपः छन्दोभूव समेन्द्रो मेघया शृणोतु अमृतस्य देवधारणो भूयासम् शरीरम् मे विदर्शनम् जिह्वा मे मधुमत्तमाभ्याम्भूरिविश्रवम् ब्रह्मण घोषोऽसि मेधया पीतः श्रुतम् मे गोपाय शान्तिः मेधा देवी दृशमाना हनागाधिश्वाधिपत्रासु मनस्यमाना त्वया जुष्टानुतमाना दुर्गान्मदेव विदधे स्वीराः त्वया जुष्टऋषभवलिके विद्वया ब्रह्मा गतश्रीरुतत्वया त्वया दुष्टस्य चित्रम् विन्ददे वसुधानो दृशस्तत्र विनोदमेते
मेधाम इंद्रो दधातु मेधाम देवी सरस्वती मेधाम ने अश्विना भावा दत्ताम पुष्कर सजा अप्सरा सुजया मेधाजं सर्वेषु जयन्मनः दैवी मेधा सरस्वती सामा मेधा सुरभिर्जुषत्वमस्वाहा आमा मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगदीर्घगम्या ऊर्जस्वती वयसा बिन्दमाना सामा मेधा सुप्रतीकादिशन्ता मयि मेधां मयि प्रजां मयि अग्निस्तेजो ददातु मयि मेधां मयि प्रजां मयि इन्द्र इन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्योग्राजो ददातु हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् ॐ शान्ति शान्ति शान्तिः शिवन्तं सदृपजम् प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये ॐ विश्वस्मै नमः विश्वं विष्णुर्षत्कारो भूतभव्यभवत्प्रभुः भूतविद्भूतविद्भावो भूतात्मा भूतवामनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षरेव च योगो योगविधां नेता प्रधानपुरुषेश्वरः नारसिंहौ श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्तानुर्भूताधिर्निरव्ययः सम्भवो भावनो भक्ता प्रभवः प्रभुरीश्वरः स्वयम्भू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनोदाता विदाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो वरप्रभुः विश्वकर्मा मनुस्पष्टा सविष्ठः सविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रदर्शनः प्रभूतस्त्रि वृद्धाम पवित्रम् मङ्गलम् वरम् ईशान प्राणप्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृजात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजापः अहः संवत्सरो व्याह प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाधिरच्युतः अशाकविरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमना सत्यः समात्मा संविदः समः अमोघकुण्डलीकाक्षोषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिश्रुतिश्रवाः अमृतशाश्वतस्थानुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्षेणो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविद्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंशश्चतुर्भुजः राजिष्णुर्भोजनम् भोक्ता सहिष्णुर्जगदादिजः अन्नगोविजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुशुरुजितः अतीन्द्रः सङ्ग्रहः सङ्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाधृतिः अनिर्देशमहु श्रीमान् हमेयात्मा महाधृतिः महेश्वासो महीभर्ता श्रीनिवासः सदाङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः परिजिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपावर्तनाभः प्रजापतिः अमृत्य सर्वभृत्सिंहः सन्दाता सन्धिमात्सिरः अजो दुर्मशनश्चास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमोदामः सत्यसत्यपराक्रमः निमिषो निमिषसर्वी वाचस्पतिवृतारथीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रवर्धनः अहसंवत्सगोवङ्गिहरिणोधरणीधरः सुप्रसादप्रसन्नात्मा विश्वदृग्विश्वभुक्तिभुः
सत्कर्ता सत्कृतस्सादुर्जङ्गर्नारायणो नरः असङ्ख्येयो प्रणेयात्मा विशिष्टशिष्टकृच्युतिः सिद्धार्थसिद्धसङ्कल्पसिद्धिकसिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविग्रश्रुतिसागरः सुभुजो दुर्धरो वाग्नी महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपश्चिदिविष्टप्रकाशनः ओजस्तेजो ऋजुगरप्रकाशात्मा प्रदापनः शुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्धो भानुशशबिन्दुसुरेश्वरः औषधम् जगदस्येतुः सत्यधर्मपराक्रमः भूतभव्यपन्नादः पवनः पावनो नरः कामः कामकृतान्तः कामः कामप्रदप्रभुः विकारिर्विकावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपस्य सहस्रचिदनन्दजिले इष्टो विशिष्टश्रिष्टेष्टश्रिखण्डीनमुषोषः क्रोधः क्रोधकर्ता विश्वबाहुर्महीधरः अच्युतप्रतिसहस्राणप्राणधोपासमानुजः अभान्वितरनिष्कानमप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दतरो दुर्यो वरधो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरशौर्यजनेश्वरः अनुगुणशतावत्तपद्मी पद्मनिलेक्षणः पद्मनाभोरविन्दाक्षपद्मगर्भशरीरहृदय महान्दो वृद्धात्मा महाक्षोग्रजः मतलक्षरो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीमांसमिति जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरस्सः महीधरो महाभागो वेगवानविनाशनः उद्भवरक्षो मनो देव श्रीगर्भपरमेश्वरः करणम् कारणम् कर्ता विगतागमनो गुरः व्यवसायो व्यवस्थानः संस्थानस्थानतो ध्रुवः परद्यपरमस्पष्टस्तुष्टपृष्टसुवेक्षणः रामो विरामो विरतो मार्गो नेयो नयो नयः वीरश्रीमधाम् श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राणप्राणदप्रणवप्रदुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरदोक्षकः ऋतुसुदर्शनकालः परमेष्ठीपरिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्थानम् प्रमाणम् बीजमौल्ययम् अहतो नतो महाकोशो महाभोगो महाधनः अनिर्विण्डस्य विष्णोः धर्मयूपो महामघः नक्षत्रणेभिर्नक्षत्रीक्षमः क्षामः समीहनः एकेज्यो महेभ्यश्च कृतः सत्रम् सदान्तिः सर्वदर्शीनिमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदः सुमुखः सूक्ष्मः सुघोषः सुमृतः सुहृद् मनोहरो जिदक्रोधो मीरभावुर्वितारणः स्वापनस्वपसोऽव्यापी नैकात्मा नैककर्मकृत् वत्सलो वत्सलो वत्सी रत्नगर्भोधनेश्वरः धर्मकृद्धर्मकृद्धर्मी सहसक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्येण सप्तस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृद्गुरुः उत्तरोगोपदृग्गोक्ता ज्ञानगम्यपुरातनः शरीरभूतभृग्गोक्ता कवीन्द्रो भूरिदक्षिणः सोमपोवृतपः सोमः पुरुयत्पुरुसत्तमः विनियोजय सत्यसन्दो दाशार्धसात्वताम्प्रतिः जीवो निनिधा साक्षी मुकुन्दोऽपिदविक्रमः अम्भो निधिर्नन्दात्मा महो दधिशयोन्धकः अजो महार्घ स्वाभाव्योजिता मित्रप्रमोदनः आनन्दोऽनन्दनोऽनन्दः सत्यधर्मादृविक्रमः महर्षिकविहाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्तृतसाध्यक्षो महाशृङ्गकृताङ्गकृत् महावराहो गोविन्दः सुषेण कनकाङ्गरी गुह्यो गभीरो गहनो गुप्तश्चक्रकदादरः वेदा स्वाङ्गोचरकृष्णो दृढसङ्कर्षणोच्युतः वर्णो वर्णो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सविष्णुर्गतिसत्तमः सुदम्भाकण्डपरशुद्धारुणो द्रविणप्रदः युवस्पृत्सत्वविज्ञाचो वाचस्पतिरयोजः त्रिसामासामनस्साम निर्वाणम् दीर्घजम् विषग सन्न्यासश्च मश्शान्तो निष्ठा शान्तिपरायणम् शुभाङ्गशान्तिदश्रष्टा कुमुदकुवलेशयः गोहितो गोपनिर्गोप्ता वृषभाक्षो वृषप्रियः अणिभक्ती वृत्तात्मा संक्षेप्ताचयमृक्षिणः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमदाम्बरः श्रीध श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः
स्वक्षस्वङ्गस्यानन्दोऽनन्तर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्येत्यच्छिन्नसंशयः उदीर्णः सर्वदःक्षुरणीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मारचिदर्कुम्भो विशुद्धात्मा विशोदनः अनिरुद्धो प्रत्युम्नो मितविक्रमः कालनेमिहावीरशौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहाहरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देशवीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरकः महाकृतौ महायज्ञा महायज्ञो महाहरिः सव्यस्तव प्रियस्तोत्रम् सुधिसोदारणप्रियः पूर्णपूर्वविदा पुण्यपुण्यकीर्तिर्णामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहरिः सत्कृतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरश्रेणो हि दुःश्रेष्ठ सन्निवासस्यामुनः भूता वासो वासुदेवः सर्वासुदेवो नः दर्पः दर्पदो दृद्धो दृद्धहोतापराजितः विश्वमूर्तिर्महामूर्त्यमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशतार्णः एकोनैकस्य भक्तकीं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्द्रनाङ्गदी वीरहावशमशून्यो कृताशीलशलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकदृवे सुमेधामेधज्योतन्यः सत्यमेधादरादरः तेजो वृषो द्विपितरः सर्वशस्त्रप्रदाम्बरः प्रग्रहो निग्रहोऽग्रो नैकशृङ्गोऽग्रदाकृजः चतुर्मूर्तिश्चतुर्पादश्चतुर्व्यूहश्चतुर्भिः चतुरात्मा चतुर्पादश्चतुर्वेदविवेकपाद समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुराविः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्त्रुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सन्तो रत्ननाभः सुलोचनः अर्को वाचनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाहृतो महाकर्तो महाभूतो महाणिः कुमुदः कुन्दरः कुन्दः पद्यज्ञः पावनो निरः अमृताशोपभवः सर्वज्ञः सर्वतोमुखः सुलभः सुप्रदर्शितः शत्रुभिः शत्रुतापनः न्यग्रोदोदुम्बरो स्वस्तश्चानूराग्रविशूदनः सहस्राक्षिः सप्तदिक्पः सप्तैदा सप्तवाहनः अमूर्तिरणगोचिन्त्यो भयकद्भयनाशनः अननुबृहकृशस्तूलो गुणवृद्धिर्गुणो महान् अनुदस्वदस्वास्य प्राग्वं शोभंशवर्धनः वारवृत्कलिधो योगी योगीश सर्वकामतः आश्रमः सुवर्णो वायुवाहनः धनुर्दरो धनुर्वेदो दण्डो दमयितातमः अपराजितः सर्वसो नियन्तायमः सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्रायः प्रियार्वोघः प्रियकृत्वेतिवर्धनः निहायशकतिर्ज्योतिर्सुरुचिर्कुतभुग्विभुः रविर्विलोचनः सूर्यः सविता रविलोचनः अनन्तोक्तभुग्भोक्ता सुरो नैकलोकृतः अनिर्विण्णः सधामश्री लोकाधिष्ठानमद्भुतः सनात्सनातनतमः कपिलः कपिलव्ययः स्वस्तिः स्वस्ति हृत्स्वस्ति स्वस्ति स्वस्ति दक्षिणः अरोद्धकुण्डलीचक्री विक्रमयूर्दशासनः शब्दादिकः शब्दशः शिशिरः शर्वरीकरः अक्रूरपेशरोदक्षो दक्षिणहक्षमिनाम्बरः विद्वत्तमो वीदमयः पुण्यश्रवणकीर्तनः उत्तारणो विश्रुतिका पुण्यो दुष्टौकनाशनः वीरहारक्षिरवसन्तो जीवनपर्यवस्थितः अनन्तरूपो नन्दश्रीनिधमन्युर्भयावलः चतुरश्लोकवीरात्मा विदिशोऽव्यादिशोदिशः अनादिपूर्वो लक्ष्मी सुवीरो रुचिराङ्गदः जन्मोजन्माभिर्भीमो भीमराक्रमः आधारणयोदाता पुष्पहासप्रजागरः ऊर्ध्वकस्य पदाचार प्राणद प्रणवप्रणः प्रमाणम् प्राणलय प्राणद प्राणजीवनः तत्त्वम् तत्त्वविदेकात्मा जन्मवृत्तिधरादिकः भूर्भुवस्वस्तरुत्सारः सविदावः यज्ञो यज्ञवर्यज्वा यज्ञाङ्गो यज्ञवारणः यज्ञप्रत्यज्ञकृत्यज्ञे यज्ञभृत्यज्ञनारणः यज्ञाङ्गकृत्यज्ञमुद्यमन्नान्नादयेव च आत्मयोनिस्मयम् जातो वैकारस्तामगायणः देवकीनन्दनः स्रष्टा चिदीश पावनाशनः शङ्करन्दीशक्रीशाङ्गदम्बागदातरः कथाङ्गमाणि रक्षोभ्यः सर्वप्रकरणायुधः
sarva prakaranaya vannamiti padamali gadishangi sangi chakri jandavi shrimar narayano vishnu vasudevo virakshato padamali gadishangi sangi chakri jandavi shrimar narayano vishnu vasudevo virakshato padamali gadishangi sangi chakri jandavi shrimar narayano vishnu vasudevo virakshato shrimadevo virakshato vannamiti శ్రీరామేతి రమే రామే మనోరమే సహస్రనామ దత్తుల్యం రామనామ రామణే శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ దత్తుల్యం రామనామ రామణే శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ దత్తుల్యం రామనామ రామణే శ్రీరామ రామ రామణ నమః కాయేన వాచా మనసేంద్రియేణ భావుద్యాత్మనా Yes, yes, I'm going to make a lie, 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 l